सत्कन्नवोद्यसनवोद्यं धाराजे मते शेषण्डः अग्न आयोगं शिववसासपोर्जविहञ्चलः आरे बाधस्वदुत्सुनाः अग्ने भवस्वस्वपास्ते मद्वस्सुवीर्यम् दधत्पोषकं रजिं मयि अग्ने पावकरोविषा मृत्वया आदेवायक्षिता प्रणपावकति इमोग्ने देवानुं इहावः उमयज्ञकुं हविष्कणः अग्निस्सुजिर्मतनमस्सु जर्विभ्रस्सुजिक्कविः सुजीरोदन आहुतः उदग्ने सुगजस्तव शुक्राद्धाचिन्तयीनते भवज्योतिर्विश्यञ्जयः ममग्ने रुद्रो असुरो महो दिवः रघुषद्धो मारुतं वृक्षजीषिषे ब्रह्माणेर्वृणेर्यादिशङ्कयः त्वं कोशानि भदत्पासुरुक्मणा देवा देवेषु श्रयध्वम् प्रथमात् द्वितीयेषु श्रयध्वम् द्वितीयात् तृतीयेषु श्रयध्वम् तृतीयात् चतुर्थेषु श्रयध्वम् चतुर्थात् पञ्चमेषु श्रयध्वम् पञ्चमात् षष्ठेषु श्रयध्वम् षष्ठात् सप्तमेषु श्रयध्वम् सप्तमात् अष्टमेषु श्रयध्वम् अष्टमात् नवमेषु श्रयध्वम् नवमात् दशमेषु श्रयध्वम् दशमात् एकादशेषु श्रयध्वम् एकादशात् द्वादशेषु श्रयध्वम् द्वादशात् त्रयोदशेषु श्रयध्वम् त्रयोदशात् चतुर्दशेषु श्रयध्वम् चतुर्दशात् पञ्चदशेषु श्रयध्वम् पञ्चदशात् षोडशेषु श्रयध्वम् षोडशात् सप्तदशेषु श्रयध्वम् सप्तदशात् अष्टादशेषु श्रयध्वम् अष्टादशात् एकान्नविपुंसेषु श्रयध्वम् एकान्नविपुंसाविपुंसेषु श्रयध्वम् विपुंसात् एकविपुंसेषु श्रयध्वम् एकविपुंसात् द्वाविपुंसेषु श्रयध्वम् द्वाविपुंसात् त्रयोविपुंसेषु श्रयध्वम् त्रयोविपुंसात् चतुर्विपुंसेषु श्रयध्वम् चतुर्विपुंसात् पञ्चविपुंसेषु श्रयध्वम् पञ्चविपुंसात् षड्विपुंसेषु श्रयध्वम् षड्विपुंसात् सप्तविपुंसेषु श्रयध्वम् सप्तविपुंसात् अष्टाविपुंसेषु श्रयध्वम् अष्टाविपुंसात् एकान्नत्रिपुंसेषु श्रयध्वम् एकान्नत्रिपुंसात् त्रिपुंसेषु श्रयध्वम् त्रिपुंसात् एकत्रिपुंसेषु श्रयध्वम् एकत्रिपुंसात् द्वात्रिपुंसेषु श्रयध्वम् द्वात्रिपुंसात् त्रयस्त्रिपुंसेषु श्रयध्वम् देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिपुंसाः उत्तरे भवत उत्तरवर्त्मान उत्तरसत्मानः यत्रा वैदं जुहोमि ब्रह्मे समर्थ्यता वयग्रस्यामपतयोरजीनाम् ॐ नमस्तस्वाहा अस्काय भवे सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वमान् भवोद्भवाय नमः
भूतस्य जातः पतिरेकासीत् सदाधारपृथिवीन्द्यामुते मां तस्मै देवाय हविषा विधेम उमामहेश्वराभ्यां नमः। गर्भस्वमवत्पदाग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं चामुते मां तस्मै देवाय हविषा विधेम उमामहेश्वराभ्यां नमः। यज्ञातो निमिषतो महित्वैकविन्द्रा जातकतो बभूव यैषे अस्य द्विमदश्वतुष्पदः तस्मै देवाय हविषा विधेम उमामहेश्वराभ्यां नमः। ब्रह्मयज्ञानं प्रथमं पुरस्तात् विषेमदः सुहृदो वेदावः समुद्रिया उपमा अस्य विष्ठाः सदस्त्रयो निमततस्सरिवः उमामहेश्वराभ्यां नमः। महीभ्यो कृशलीकरण इमं यज्ञं विमिक्षता उमामहेश्वराभ्यां नमः। उपस्वादय पृथिवीं पुनर्द्यां पुरुत्राते मनुतां विष्णुरं जगत् सजङ्गुभे सजोरिन्द्रेण देवैर्यो रात्रमीयो अवसरेण शत्रून् उमामहेश्वराभ्यां नमः। आग्नेय सुपथादाये अस्मान् विश्वानि देव वजुनानि विद्वान् योऽध्यस्मद्युहदानमेन भूयिष्ठान् ते नमोऽस्तिं विधेम उमामहेश्वराभ्यां नमः। यावे अग्ने रुद्रिया तनोस्तया नः पाहिमस्यास्ते स्वाहा यावे अग्ने यासया रजासया हरासया तमोर्वरिष्ठारक्वरे सोऽग्रं वधो अपावधि वेषं वधो अपावधि स्वाहा उमामहेश्वराभ्यां नमः। इमञ्जलप्रस्तरमाहिषीकाङ्कितोभिः संविधानः आत्मावृन्दात् कविभस्मावहन्ते नानाजन हरिनामालय स्वाहा उमामहेश्वराभ्यां नमः। शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकशङ्काशं गणेत्रं पञ्चवक्त्रं गङ्गाधरं दशभुजं सर्वाभरणभूषितं वीरग्रीवं शशाङ्काङ्गं नागयज्ञोपवीर्यं राष्ट्रधर्मोत्करीयं च वरेण्यभयप्रदं कमण्डलवक्षसूत्राभ्यां मह्यं शूलपाणिनं गलन्वन्विङ्गलजटाचिकामध्योदधारिणं सहस्रं रथमारूढं ममादेहार्थधारिणम् अमृतेनामृतं शान्तं दिव्यभोगसमन्वितं दिव्येकटासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा सम्यक् ततो निधनमारभेत् प्रजनने ब्रह्मातिष्ठतो आर्योर्विष्णुस्तिष्ठतो अश्वयोर्हरस्तिष्ठतो बाह्वोरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे बसवस्तिष्ठन्तो पत्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यो तिष्ठेता अग्नयोरश्विनो तिष्ठेता ललाटे रुद्रास्तिष्ठन्तो मूर्ध्यादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायां वामदेवस्तिष्ठतो पृष्ठे विनायके तिष्ठतो पुरतः शूले तिष्ठतो पार्श्वयो शिवाशङ्करो तिष्ठेता सर्वतो भाग्यस्तिष्ठतो ततो बहिः सर्वतो द्विज्वाला बाला परिवृतस्तिष्ठतो सर्वे शृङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तो मां रक्षन्तो सर्वान् महाजनान् रक्षन्तु
मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रुतः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रुतः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रुतः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि विश्वो मे श्रोत्रे श्रुताः श्रोत्रं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रुताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिवि मे शरीरे श्रुता शरीरं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओर्वस्पतयो मे लोमसि श्रुताः लोमानि हृदये हृदयं मयि अमृतं ब्रह्मणि इन्द्रो मे हृदये श्रुतः वरं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि मणिपिण्डो मे भूर्भिः श्रुतः ऊर्ध्वा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रुतः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा महात्मनि श्रुतः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्महात्मा पुनरायुरागादे पुनर्प्राणः पुनराभूतमागादे वैश्वानरो वस्तुनिर्वाणधानः अन्तस्तत्त्वमतस्य गोपाः आराधितो मनुष्येष्वं सिद्धे देवागादति आराधयामि भक्त्यात्मा महेश्वरा हर हर नमः पार्वती संपत्ति महादेव्यै शिवायै शरणं नमः जगत्ये भद्रायै नियता प्रणतास्मता ॐ नमश्चण्डिकायै ॐ श्रीरूपागा शक्रादयस्वरणान्यवेदिये तस्मिन् मुदात्मनि सुराणि भवेतदेव्या परिपालनाय नासाय चातु भवयस्य मतिं करोतु नास्ते स्वयं सुकृतिनां भवने स्वलक्ष्मीः पापात्मनां कृतिशयां हृदयेन बुद्धिः श्रद्धा सदां कुलजनः प्रभवस्वरज्ञा तां तात्मपरिपालयते विश्वं किं सुरक्षयकानि भूरि किंसाहवेषु दलितानि सभाजियानि सर्वेषु देव्यसुरदेवगणादिकेषु तेन समर्थ जगदां त्रिगुणादिदोषैः यज्ञायते हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगद
सकलं प्रभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्यास्तमस्तसुरदा समुदीरहेण पृथ्वीं प्रयातु सकलेषु महेषु देवी स्वाहा शिवै पितृगणस्य चतुर्थे हेतुः उच्चार्यते त्वमदेव जनैः स्वधाता या मुक्तिहेतुरविचिन्त्यमहाप्रदात्वम् अभ्यस्तते सुनयतेन्द्रियतत्त्वसारैः मोक्षादिभिर्मणिभिरस्तमस्तदोषैः विद्यादिशा भगवती परमाहि देवी शब्दात्मिकासु विमलव्यजुषां निधानम् उद्गीतनं न्यवतवाषवदां दधाम्ना देवी त्वयि भगवती भवभावनाय वार्तादिशर्वजगतां परमात्म्यहन्त्री मेधासि देवी विदिताखिलशास्त्रधारा दुर्गादिदुर्गभवदाकरणौरसङ्गा श्रीकैतवारिहृदयकङ्काभिवासा गौरी त्वमेव सशोभिप्रतिष्ठा नीलत्सहातममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं बृहदमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा सुरेतुकुमिदं भ्रुकुटीकरालम् उद्यच्छलाङ्कसदृशच्छवियन्नसद्यः प्राणान्मोदमहितस्तदतीव चित्रम् कैर्ष्येद्यते हि कुकुलान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयति कोपवती कुलानि विज्ञातवेतदमेव यतस्तवेतते नीलं बलं सुविबलं महिषासुरस्य तेषं वदा जगवते धनाविशेषाम् तेषां जनाविशेषभगवन्तः धन्याश्रयेव नृजात्मजवत्यधाराः येषां सुराभ्युदया भवती प्रसन्ना धन्यानि देवि सकलानि सदैव कर्माणि अध्यात्मं प्रतिदिनं सुखदीकरोति सर्गं प्रयाति जगतो भवति प्रसादात् लोकत्रये विभवता कृते विषेण दुर्गे स्मृता हरसि कमसेजन्तो तस्मै स्मृतामदिवदेव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदा प्रचित्ता येभिर्हरेण जगतो सुखं तथैते कुर्वन्तनामनरकाय धियानपापम् सङ्ग्राममृत्युमधिगम्यदिवं प्रयान्तु मत्तेन महितान् विहंसि देवी दुष्टैव किं न भवति प्रकरोति भस्म सर्वावतारणे प्रहिमानितस्त्रम् लोकान् प्रयान्ति सहस्रभूताः इत्थं पदभवति ते स्वहिते साध्वी खड्गप्रभानिकरविस्मरणे ततोऽग्रैः शूलाग्रगात्रिमहेन दृशोऽसुराणाम् यन्नागदावदेवं समवन्तखण्ड योग्याननं नवविलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं भवदेवशीलम् रूपं तथैव नविचिन्त्यमतुल्यमन्यैः नीर्यसहस्रहृदेव पराक्रमाणाम् वैरिष्ठविप्रकटदेव तया पयेत्थम् एवापमा भवते स्य पराक्रमस्य रूपं सहस्रभयार्यहारिरुद्र श्रिते कृपासवर्णस्तदा चतुष्टा त्वय्येव चेतुवरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं प्रभुनाशनेन प्राणन्तया नवनमोऽर्धनि देति हत्वा नीतादिवं प्रभवना वयमप्यमास्त्वम् अस्माकमन्वतसुरादिभवन्नमस्ते शूलेन पाहितो देवि पाहि खड्गेन साम्बिके खड्गास्त्वेन पाहि तापज्यानि स्वयेन च राजां रक्ष प्रदेशान् दण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मयोगस्य उत्तरस्यान्तरेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्येशतरन्दिके यानि राष्ट्रशोधानि ते रक्षास्मात्सदाहुम् खड्गशूलकादीनि यानि दास्तानि तेऽम्बिके
तस्मात् रक्षसर्वतः ऋषिरुवाच एवं स्तुता दुरे सुषुमे भवैः अच्छिदानुग्रहां धात्रे तथा गन्धानुलेपनैः भक्त्या समस्ते सुसरे धीरे धूमे सुदूपिता रामप्रसाद सुखी नमस्तान् प्रदां सुराय देव्योवाच वयतां तथा सर्वे यस्मत्वाभिवाञ्छितम् देवा ऊचुः भगवद्जागृतं सर्वं न किञ्चन वशिष्यते यदयं निहतः महिदासुरः यदि चापि यस्मयास्माकं महेश्वरी संस्कृता त्वन्नो हिंसेथा परमावतः संस्कृता त्वन्नो हिंसेथा परमावतः संस्कृता त्वन्नो हिंसेथा परमावतः यस्य मध्यस्थमेने विश्वांतो शक्यमलाङ्गने तस्य विद्धत्य विभवेत् धनराजसम्पदा वृद्धये त्वत्प्रसन्नात्वं भवेथा सर्वदां विषे ऋषिरोवा